पठामि अहम् पठितवान् अहम् पठिष्यामि अहम् पठिष्यामि बालकः पठिष्यति पिता पठिष्यति रमानन्दः पठिष्यति पठति रमानन्दः पठति रमानन्दः पठितवान् रमानन्दः पठिष्यति राधा राधा पठति राधा पठितवती राधा पठिष्यति राधा पठिष्यति आनन्दः पठिष्यति भेदः न माता पठिष्यति श्वः इदानीं अथवा सायङ्काले मम माता सायङ्काले पठिष्यति पिता सायङ्काले पठिष्यति पठिष्यति श्लोकं पठिष्यति पुत्रः सायङ्काले श्लोकं पठिष्यति पुत्री सायङ्काले श्लोकं पठिष्यति गमिष्यति श्वः अहं त्रिचीनगरं गमिष्यामि मम सहोदरः सेलं नगरं अथवा कन्याकुमारीनगरं गमिष्यति मम सहोदरः श्वः कन्याकुमारीनगरं गमिष्यति वाक्यं वदतु किमपि किमपि श्वः वैद्यां धनं दास्यामि गमिष्यति अहं दास्यामि उत्तमेव गमिष्यति सहोदरः गमिष्यति अहं गमिष्यामि अनन्तरं ह्यः वा श्वः वा इति निर्णयं करोतु ह्यः इति ते गतवती ह्यः भगिनी ह्यः एकः कुत्रापि गतवती श्वः गमिष्यति श्वः गमिष्यति अहं श्वः गमिष्यामि कुत्र गमिष्यति विवाहमण्डपं गमिष्यामि बेङ्गलूरु गमिष्यामि अनन्तरं भवती एकवाक्यं वदतु पूरीं गमिष्यामि अहं श्वः पूरीं गमिष्यामि अनन्तरं पठिष्यामि बालकः सर्वदा वदति माता वदति पठतु अहं श्वः पठिष्यामि अथवा सायङ्काले पठिष्यामि क्रीडतु इति वदति चेत् बालकः श्वः क्रीडिष्यामि अस्तु धावति क्रीडति बालकानां स्वभावः श्वः पठिष्यामि अथवा बालकः अथवा सहोदरः अथवा राधाकृष्णः अथवा अर्चकः भवतु गायकः भवतु भिन्नभिन्नपदानि गायकः श्वः गास्यति गायति गास्यति गायति गास्यति यः गायकः गीतवान् अद्य गायकः गायति यः गायकः गीतवान् गायिका गीतवती श्वः गायकः गास्यति गायिका गास्यति गायिका गास्यति अनन्तरम् अन्ये किमपि किमपि वदन्तु किमपि एकवाक्यम् पठिष्यति अहं वदामि भवतः रूपं वदतु पठति लिखति लेखिष्यति अत्र पुरुषः भवतु पुरुषः अपि बालकः लेखिष्यति बालिका लेखिष्यति समानमेव अत्र भेदः नास्ति अनन्तरं धावति धावति धाविष्यति हसति हसिष्यति क्रीडति क्रीडिष्यति वदतु सहोदरः अथवा कुमारः क्रीडिष्यति बालकुमारी क्रीडिष्यति क्रीडति क्रीडिष्यति लेखिष्यति परीक्षा परीक्षा लेखिष्यति बालकः आगामिसप्ताहे परीक्षां लेखिष्यति एकं वाक्यं वदतु
आगमिष्यति श्वः मम पिता बेंगलुरुतः आगमिष्यति अच्छा बहुत ही एक वाक्य भारत गोष्ठी स्मरामि शीघ्रमेकवाक्यमदन्तु ललिता भगिनी आगतवती अहं दृष्टवती कुत्र अस्ति अत्र अस्ति मम मित्रस्य नाम विस्मृतवती शीघ्रं वरुणः आपणतः शाटिकां क्रीणाति क्रेष्यति श्वः क्रेष्यामि कः क्रेष्यति पतिः आपणतः श्वः शाटिकां पतिः क्रेष्यति श्वः छात्राः परीक्षासमये प्रातःकाले एव पठिष्यन्ति परिश्रमं कुर्वन्ति पठिष्यन्ति बालकाः परीक्षासमये एव पठिष्यन्ति